श्री शिवरुद्राभिषेकम। जय शिव शंकर, हर हर महादेव। प्रिय भक्तों, भगवान भोलेनाथ को रुद्राभिषेक बहुत ही प्रिय है। वैसे तो किसी भी दिन रुद्राभिषेक किया जा सकता है, लेकिन सोमवार, त्रयोदशी, महाशिवरात्रि का दिन रुद्राभिषेक के लिए बहुत ही खास होता है। रुद्राभिषेक स्तोत्र का पाठ कर महादेव के अभिषेक अवश्य करना चाहिए। इस लघु रुद्राभिषेक स्तोत्र का 11 बार पाठ कर नियम पूर्वक अभिषेक करने से जीवन के हर कष्ट से छुटकारा मिलता है और भविष्य में आने वाला संकट भी नहीं रहता है। तांबे का लोटा लें, उसमें शुद्ध जल डालें और दूध, चावल, बिल्वपत्र, दूर्वा, सफ़ेद तिल, घी मिला करके शिवलिंग पर घृत धारा चालू कर इस लघु रुद्राभिषेक स्तोत्र का पठन कम से कम 11 बार श्रद्धा पूर्वक करें, जिससे आने वाली आधी व्याधि टल जाती है और साथ ही सुख समृद्धि और शांति की प्राप्ति होती है तथा साथ ही देवों के देव महादेव की असीम कृपा प्राप्त होती है। आइए श्रद्धा और भक्ति के साथ में श्री शिव रुद्राभिषेक स्तोत्र को श्रवण करते हैं। श्री रुद्राभिषेक स्तोत्रम्। ॐ सर्वदेवेभ्यो नमः। ॐ नमो भवाय सर्वाय रुद्राय वरदाय च पशूनां पतये नित्यं उग्राय च कपर्दिने महादेवाय भीमाय त्र्यंबकाय च शान्तये ईशानाय मखत्नाय नमोस्त्वन्दकघातिने कुमारगुरवे तुभ्यं नीलग्रीवाय वेदसे पिनाकिने हिवस्याय सत्याय विभवे सदा विलोहिताय धूम्राय व्याधायानपराजिते नित्यनीलिसखण्डाय शूलिने दिव्यचक्षुषे हन्त्रे गोप्त्रे त्रिनेत्राय व्याधाय वसुरेतसे अचिन्त्यायाम्बिकाभर्त्रे सर्वदेवस्तुताय च वृषध्वजाय मुण्डाय त्रिजटिने ब्रह्मचारिणे तप्यमानाय शिलले ब्रह्मण्यायाजिताय च विश्वात्मने विश्वसृजे विश्वमावृत्य तिष्ठते नमो नमस्ते सेव्याय भूतानां प्रभवे सदा ब्रह्मवक्त्राय सर्वाय शंकराय शिवाय च नमोऽस्तु वाचस्पतये प्रजानां पतये नमः। नमो विश्वस्य पतये महतां पतये नमः। नमः सहस्रीशरसे सहस्रभुजमृत्यवे सहस्रनेत्रपादाय नमो संख्येय कर्मणे नमो हिरण्यवर्णाय हिरण्यकवचाय च भक्तानुकम्पिने नित्यं सिद्ध्यतां नो वरः प्रभो। एवं स्तुत्वा महादेवं वासुदेवः सहार्जुना प्रसादयामास भवं तदा ह्यस्त्रोपलब्धये। श्रीशाम्ब सदाशिवार्पणमस्तु। ॐ नमो भवाय सर्वाय रुद्राय वरदाय च पशूनां पतये नित्यं उग्राय च कपर्दिने महादेवाय भीमाय त्र्यंबकाय च शान्तये ईशानाय मखत्नाय नमोस्त्वन्दकघातिने कुमारगुरवे तुभ्यं नीलग्रीवाय वेदसे पिनाकिने हिवस्याय सत्याय विभवे सदा विलोहिताय धूम्राय। व्याधायानपराजिते। नित्यनीलिसखण्डाय शूलिने दिव्यचक्षुषे हन्त्रे गोप्त्रे त्रिनेत्राय व्याधाय वसुरेतसे। अचिन्त्यायाम्बिकाभर्त्रे सर्वदेवस्तुताय च वृषध्वजाय मुण्डाय त्रिजटिने ब्रह्मचारिणे। तप्यमानाय शिलले ब्रह्मण्यायाजिताय च विश्वात्मने विश्वसृजे विश्वमावृत्य तिष्ठते। नमो नमस्ते सेव्याय भूतानां प्रभवे सदा ब्रह्मवक्त्राय सर्वाय शङ्कराय शिवाय च। नमोऽस्तु वाचस्पतये प्रजानां पतये नमः। नमो विश्वस्य पतये महतां पतये नमः। नमः सहस्रीशरसे सहस्रभुजमृत्यवे सहस्रनेत्रपादाय नमो संख्येय कर्मणे। नमो हिरण्यवर्णाय हिरण्यकवचाय च भक्तानुकम्पिने नित्यं सिद्ध्यतां नो वरः प्रभो। एवं स्तुत्वा महादेवं वासुदेवः सहार्जुना प्रसादयामास भवं तदा ह्यस्त्रोपलब्धये। श्रीशाम्ब सदाशिवार्पणमस्तु। ॐ नमो भवाय सर्वाय रुद्राय वरदाय च पशूनां पतये नित्यं उग्राय च कपर्दिने। महादेवाय भीमाय त्र्यम्बकाय च शान्तये ईशानाय मखत्नाय नमोस्त्वन्दकघातिने। कुमारगुरवे तुभ्यं नीलग्रीवाय वेदसे पिनाकिने हिवस्याय सत्याय विभवे सदा। विलोहिताय धूम्राय व्याधायानपराजिते नित्यनीलिसखण्डाय शूलिने दिव्यचक्षुषे हन्त्रे गोप्त्रे त्रिनेत्राय व्याधाय वसुरेतसे। अचिन्त्यायाम्बिकाभर्त्रे सर्वदेवस्तुताय च वृषध्वजाय मुण्डाय त्रिजटिने ब्रह्मचारिणे। तप्यमानाय शिलले ब्रह्मण्यायाजिताय च विश्वात्मने विश्वसृजे विश्वमावृत्य तिष्ठते। नमो नमस्ते सेव्याय भूतानां प्रभवे सदा ब्रह्मवक्त्राय सर्वाय शङ्कराय शिवाय च। नमोऽस्तु वाचस्पतये प्रजानां पतये नमः। नमो विश्वस्य पतये महतां पतये नमः। नमः सहस्रीशरसे सहस्रभुजमृत्यवे सहस्रनेत्रपादाय नमो संख्येय कर्मणे। नमो हिरण्यवर्णाय हिरण्यकवचाय च भक्तानुकम्पिने नित्यं सिद्ध्यतां नो वरः प्रभो। एवं स्तुत्वा महादेवं वासुदेवः सहार्जुना प्रसादयामास भवं तदा ह्यस्त्रोपलब्धये। श्रीशाम्ब सदाशिवार्पणमस्तु। ॐ नमो भवाय सर्वाय रुद्राय वरदाय च पशूनां पतये नित्यं उग्राय च कपर्दिने। महादेवाय भीमाय त्र्यम्बकाय च शान्तये ईशानाय मखत्नाय नमोस्त्वन्दकघातिने। कुमारगुरवे तुभ्यं नीलग्रीवाय वेदसे पिनाकिने हिवस्याय सत्याय विभवे सदा। विलोहिताय धूम्राय व्याधायानपराजिते। नित्यनीलिसखण्डाय शूलिने दिव्यचक्षुषे हन्त्रे गोप्त्रे त्रिनेत्राय व्याधाय वसुरेतसे अचिन्त्यायाम्बिकाभर्त्रे सर्वदेवस्तुताय च वृषध्वजाय मुण्डाय त्रिजटिने ब्रह्मचारिणे तप्यमानाय शिलले ब्रह्मण्यायाजिताय च विश्वात्मने विश्वसृजे विश्वमावृत्य तिष्ठते। नमो नमस्ते सेव्याय भूतानां प्रभवे सदा ब्रह्मवक्त्राय सर्वाय शङ्कराय शिवाय च। नमोऽस्तु वाचस्पतये प्रजानां पतये नमः। नमो विश्वस्य पतये महतां पतये नमः। नमः सहस्रीशरसे सहस्रभुजमृत्यवे सहस्रनेत्रपादाय नमो संख्येय कर्मणे। नमो हिरण्यवर्णाय हिरण्यकवचाय च भक्तानुकम्पिने नित्यं सिद्ध्यतां नो वरः प्रभो। एवं स्तुत्वा महादेवं वासुदेवः सहार्जुना प्रसादयामास भवं तदा ह्यस्त्रोपलब्धये। श्रीशाम्ब सदाशिवार्पणमस्तु। ॐ नमो भवाय सर्वाय रुद्राय वरदाय च पशूनां पतये नित्यम् उग्राय च कपर्दिने महादेवाय भीमाय त्र्यम्बकाय च शान्तये ईशानाय मखत्नाय नमोस्त्वन्दकघातिने कुमारगुरवे तुभ्यं नीलग्रीवाय वेधसे पिनाकिने हिवस्याय सत्याय विभवे सदा विलोहिताय धूम्राय व्याधायान पराजिते नित्यनीलिसखण्डाय शूलिने दिव्यचक्षुषे हन्त्रे गोप्त्रे त्रिनेत्राय व्याधाय वसुरेतसे अचिन्त्यायाम्बिकाभर्त्रे सर्वदेवस्तुताय च वृषध्वजाय मुण्डाय त्रिजटिने ब्रह्मचारिणे तप्यमानाय शिलले ब्रह्मण्यायाजिताय च विश्वात्मने विश्वसृजे विश्वमावृत्य तिष्ठते। नमो नमस्ते सेव्याय भूतानां प्रभवे सदा ब्रह्मवक्त्राय सर्वाय शङ्कराय शिवाय च। नमोऽस्तु वाचस्पतये प्रजानां पतये नमः। नमो विश्वस्य पतये महतां पतये नमः। नमः सहस्रीशरसे सहस्रभुजमृत्यवे सहस्रनेत्रपादाय नमो संख्येय कर्मणे। नमो हिरण्यवर्णाय हिरण्यकवचाय च भक्तानुकम्पिने नित्यं सिद्ध्यतां नो वरः प्रभो। एवं स्तुत्वा महादेवं वासुदेवः सहार्जुना प्रसादयामास भवं तदा ह्यस्त्रोपलब्धये। श्रीशाम्ब सदाशिवार्पणमस्तु। ॐ नमो भवाय सर्वाय रुद्राय वरदाय च पशूनां पतये नित्यम् उग्राय च कपर्दिने महादेवाय भीमाय त्र्यम्बकाय च शान्तये ईशानाय मखत्नाय नमोस्त्वन्दकघातिने कुमारगुरवे तुभ्यं नीलग्रीवाय वेधसे पिनाकिने हिवस्याय सत्याय विभवे सदा विलोहिताय धूम्राय व्याधायान पराजिते। नित्यनीलिसखण्डाय शूलिने दिव्यचक्षुषे हन्त्रे गोप्त्रे त्रिनेत्राय व्याधाय वसुरेतसे अचिन्त्यायाम्बिकाभर्त्रे सर्वदेवस्तुताय च वृषध्वजाय मुण्डाय त्रिजटिने ब्रह्मचारिणे तप्यमानाय शिलले ब्रह्मण्यायाजिताय च विश्वात्मने विश्वसृजे विश्वमावृत्य तिष्ठते। नमो नमस्ते सेव्याय भूतानां प्रभवे सदा ब्रह्मवक्त्राय सर्वाय शङ्कराय शिवाय च। नमोऽस्तु वाचस्पतये प्रजानां पतये नमः। नमो विश्वस्य पतये महतां पतये नमः। नमः सहस्रीशरसे सहस्रभुजमृत्यवे सहस्रनेत्रपादाय नमो संख्येय कर्मणे। नमो हिरण्यवर्णाय हिरण्यकवचाय च भक्तानुकम्पिने नित्यं सिद्ध्यतां नो वरः प्रभो। एवं स्तुत्वा महादेवं वासुदेवः सहार्जुना प्रसादयामास भवं तदा ह्यस्त्रोपलब्धये। श्रीशाम्ब सदाशिवार्पणमस्तु। ॐ नमो भवाय सर्वाय रुद्राय वरदाय च पशूनां पतये नित्यम् उग्राय च कपर्दिने महादेवाय भीमाय त्र्यम्बकाय च शान्तये ईशानाय मखत्नाय नमोस्त्वन्दकघातिने कुमारगुरवे तुभ्यं नीलग्रीवाय वेदसे पिनाकिने हिवस्याय सत्याय विभवे सदा विलोहिताय धूम्राय व्याधायान पराजिते नित्यनीलिसखण्डाय शूलिने दिव्यचक्षुषे हन्त्रे गोप्त्रे त्रिनेत्राय व्याधाय वसुरेतसे अचिन्त्यायाम्बिकाभर्त्रे सर्वदेवस्तुताय च वृषध्वजाय मुण्डाय त्रिजटिने ब्रह्मचारिणे तप्यमानाय शिलले ब्रह्मण्यायाजिताय च विश्वात्मने विश्वसृजे विश्वमावृत्य तिष्ठते। नमो नमस्ते सेव्याय भूतानां प्रभवे सदा ब्रह्मवक्त्राय सर्वाय शङ्कराय शिवाय च। नमोऽस्तु वाचस्पतये प्रजानां पतये नमः। नमो विश्वस्य पतये महतां पतये नमः। नमः सहस्रीशरसे सहस्रभुजमृत्यवे सहस्रनेत्रपादाय नमो संख्येय कर्मणे। नमो हिरण्यवर्णाय हिरण्यकवचाय च भक्तानुकम्पिने नित्यं सिद्ध्यतां नो वरः प्रभो। एवं स्तुत्वा महादेवं वासुदेवः सहार्जुना प्रसादयामास भवं तदा ह्यस्त्रोपलब्धये। श्रीशाम्ब सदाशिवार्पणमस्तु। ॐ नमो भवाय सर्वाय रुद्राय वरदाय च पशूनां पतये नित्यम् उग्राय च कपर्दिने महादेवाय भीमाय त्र्यम्बकाय च शान्तये ईशानाय मखत्नाय नमोस्त्वन्दकघातिने कुमारगुरवे तुभ्यं नीलग्रीवाय वेदसे पिनाकिने हिवस्याय सत्याय विभवे सदा विलोहिताय धूम्राय व्याधायान पराजिते। नित्यनीलिसखण्डाय शूलिने दिव्यचक्षुषे हन्त्रे गोप्त्रे त्रिनेत्राय व्याधाय वसुरेतसे अचिन्त्यायाम्बिकाभर्त्रे सर्वदेवस्तुताय च वृषध्वजाय मुण्डाय त्रिजटिने ब्रह्मचारिणे तप्यमानाय शिलले ब्रह्मण्यायाजिताय च विश्वात्मने विश्वसृजे विश्वमावृत्य तिष्ठते। नमो नमस्ते सेव्याय भूतानां प्रभवे सदा ब्रह्मवक्त्राय सर्वाय शङ्कराय शिवाय च। नमोऽस्तु वाचस्पतये प्रजानां पतये नमः। नमो विश्वस्य पतये महतां पतये नमः। नमः सहस्रीशरसे सहस्रभुजमृत्यवे सहस्रनेत्रपादाय नमो संख्येय कर्मणे। नमो हिरण्यवर्णाय हिरण्यकवचाय च भक्तानुकम्पिने नित्यं सिद्ध्यतां नो वरः प्रभो। एवं स्तुत्वा महादेवं वासुदेवः सहार्जुना प्रसादयामास भवं तदा ह्यस्त्रोपलब्धये। श्रीशाम्ब सदाशिवार्पणमस्तु। ॐ नमो भवाय सर्वाय रुद्राय वरदाय च पशूनां पतये नित्यम् उग्राय च कपर्दिने महादेवाय भीमाय त्र्यम्बकाय च शान्तये ईशानाय मखत्नाय नमोस्त्वन्दकघातिने कुमारगुरवे तुभ्यं नीलग्रीवाय वेधसे पिनाकिने हिवस्याय सत्याय विभवे सदा विलोहिताय धूम्राय व्याधायान पराजिते नित्यनीलिसखण्डाय शूलिने दिव्यचक्षुषे हन्त्रे गोप्त्रे त्रिनेत्राय व्याधाय वसुरेतसे अचिन्त्यायाम्बिकाभर्त्रे सर्वदेवस्तुताय च वृषध्वजाय मुण्डाय त्रिजटिने ब्रह्मचारिणे तप्यमानाय शिलले ब्रह्मण्यायाजिताय च विश्वात्मने विश्वसृजे विश्वमावृत्य तिष्ठते। नमो नमस्ते सेव्याय भूतानां प्रभवे सदा ब्रह्मवक्त्राय सर्वाय शङ्कराय शिवाय च। नमोऽस्तु वाचस्पतये प्रजानां पतये नमः। नमो विश्वस्य पतये महतां पतये नमः। नमः सहस्रीशरसे सहस्रभुजमृत्यवे सहस्रनेत्रपादाय नमो संख्येय कर्मणे। नमो हिरण्यवर्णाय हिरण्यकवचाय च भक्तानुकम्पिने नित्यं सिद्ध्यतां नो वरः प्रभो। एवं स्तुत्वा महादेवं वासुदेवः सहार्जुना प्रसादयामास भवं तदा ह्यस्त्रोपलब्धये। श्रीशाम्ब सदाशिवार्पणमस्तु। ॐ नमो भवाय सर्वाय रुद्राय वरदाय च पशूनां पतये नित्यम् उग्राय च कपर्दिने महादेवाय भीमाय त्र्यम्बकाय च शान्तये ईशानाय मखत्नाय नमोस्त्वन्दकघातिने कुमारगुरवे तुभ्यं नीलग्रीवाय वेधसे पिनाकिने हिवस्याय सत्याय विभवे सदा विलोहिताय धूम्राय व्याधायान पराजिते नित्यनीलिसखण्डाय। शूलिने दिव्यचक्षुषे हन्त्रे गोप्त्रे त्रिनेत्राय व्याधाय वसुरेतसे अचिन्त्यायाम्बिकाभर्त्रे सर्वदेवस्तुताय च वृषध्वजाय मुण्डाय त्रिजटिने ब्रह्मचारिणे तप्यमानाय शिलले ब्रह्मण्यायाजिताय च विश्वात्मने विश्वसृजे विश्वमावृत्य तिष्ठते। नमो नमस्ते सेव्याय भूतानां प्रभवे सदा ब्रह्मवक्त्राय सर्वाय शङ्कराय शिवाय च। नमोऽस्तु वाचस्पतये प्रजानां पतये नमः। नमो विश्वस्य पतये महतां पतये नमः। नमः सहस्रीशरसे सहस्रभुजमृत्यवे सहस्रनेत्रपादाय नमो संख्येय कर्मणे। नमो हिरण्यवर्णाय हिरण्यकवचाय च भक्तानुकम्पिने नित्यं सिद्ध्यतां नो वरः प्रभो। एवं स्तुत्वा महादेवं वासुदेवः सहार्जुना प्रसादयामास भवं तदा ह्यस्त्रोपलब्धये। श्रीशाम्ब सदाशिवार्पणमस्तु। ॐ नमो भवाय सर्वाय रुद्राय वरदाय च पशूनां पतये नित्यम् उग्राय च कपर्दिने महादेवाय भीमाय त्र्यम्बकाय च शान्तये ईशानाय मखत्नाय नमोऽस्त्वन्धकघातिने कुमारगुरवे तुभ्यं नीलग्रीवाय वेदसे पिनाकिने हिवस्याय सत्याय विभवे सदा विलोहिताय धूम्राय व्याधायान पराजिते नित्यनीलिसखण्डाय शूलिने दिव्यचक्षुषे हन्त्रे गोप्त्रे त्रिनेत्राय व्याधाय वसुरेतसे अचिन्त्यायाम्बिकाभर्त्रे सर्वदेवस्तुताय च वृषध्वजाय मुण्डाय त्रिजटिने ब्रह्मचारिणे तप्यमानाय शिलले ब्रह्मण्यायाजिताय च विश्वात्मने विश्वसृजे विश्वमावृत्य तिष्ठते। नमो नमस्ते सेव्याय भूतानां प्रभवे सदा ब्रह्मवक्त्राय सर्वाय शङ्कराय शिवाय च। नमोऽस्तु वाचस्पतये प्रजानां पतये नमः। नमो विश्वस्य पतये महतां पतये नमः। नमः सहस्रीशरसे सहस्रभुजमृत्यवे सहस्रनेत्रपादाय नमो संख्येय कर्मणे। नमो हिरण्यवर्णाय हिरण्यकवचाय च भक्तानुकम्पिने नित्यं सिद्ध्यतां नो वरः प्रभो। एवं स्तुत्वा महादेवं वासुदेवः सहार्जुना प्रसादयामास भवं तदा ह्यस्त्रोपलब्धये। श्रीशाम्ब सदाशिवार्पणमस्तु। ॐ नमो भवाय सर्वाय रुद्राय वरदाय च पशूनां पतये नित्यम् उग्राय च कपर्दिने महादेवाय भीमाय त्र्यम्बकाय च शान्तये ईशानाय मखत्नाय नमोऽस्त्वन्धकघातिने कुमारगुरवे तुभ्यं नीलग्रीवाय वेदसे पिनाकिने हिवस्याय सत्याय विभवे सदा विलोहिताय धूम्राय व्याधायान पराजिते नित्यनीलिसखण्डाय शूलिने दिव्यचक्षुषे। हन्त्रे गोप्त्रे त्रिनेत्राय व्याधाय वसुरेतसे अचिन्त्यायाम्बिकाभर्त्रे सर्वदेवस्तुताय च वृषध्वजाय मुण्डाय त्रिजटिने ब्रह्मचारिणे तप्यमानाय शिलले ब्रह्मण्यायाजिताय च विश्वात्मने विश्वसृजे विश्वमावृत्य तिष्ठते। नमो नमस्ते सेव्याय भूतानां प्रभवे सदा ब्रह्मवक्त्राय सर्वाय शङ्कराय शिवाय च। नमोऽस्तु वाचस्पतये प्रजानां पतये नमः। नमो विश्वस्य पतये महतां पतये नमः। नमः सहस्रीशरसे सहस्रभुजमृत्यवे सहस्रनेत्रपादाय नमो संख्येय कर्मणे। नमो हिरण्यवर्णाय हिरण्यकवचाय च भक्तानुकम्पिने नित्यं सिद्ध्यतां नो वरः प्रभो। एवं स्तुत्वा महादेवं वासुदेवः सहार्जुना प्रसादयामास भवं तदा ह्यस्त्रोपलब्धये। श्रीशाम्ब सदाशिवार्पणमस्तु। ॐ नमो भवाय सर्वाय रुद्राय वरदाय च पशूनां पतये नित्यम् उग्राय च कपर्दिने महादेवाय भीमाय त्र्यम्बकाय च शान्तये ईशानाय मखत्नाय नमोऽस्त्वन्धकघातिने कुमारगुरवे तुभ्यं नीलग्रीवाय वेधसे पिनाकिने हिवस्याय सत्याय विभवे सदा विलोहिताय धूम्राय व्याधायान पराजिते नित्यनीलिसखण्डाय शूलिने दिव्यचक्षुषे हन्त्रे गोप्त्रे त्रिनेत्राय व्याधाय वसुरेतसे अचिन्त्यायाम्बिकाभर्त्रे सर्वदेवस्तुताय च वृषध्वजाय मुण्डाय त्रिजटिने ब्रह्मचारिणे तप्यमानाय शिलले ब्रह्मण्यायाजिताय च विश्वात्मने विश्वसृजे विश्वमावृत्य तिष्ठते। नमो नमस्ते सेव्याय भूतानां प्रभवे सदा ब्रह्मवक्त्राय सर्वाय शङ्कराय शिवाय च। नमोऽस्तु वाचस्पतये प्रजानां पतये नमः। नमो विश्वस्य पतये महतां पतये नमः। नमः सहस्रीशरसे सहस्रभुजमृत्यवे सहस्रनेत्रपादाय नमो संख्येय कर्मणे। नमो हिरण्यवर्णाय हिरण्यकवचाय च भक्तानुकम्पिने नित्यं सिद्ध्यतां नो वरः प्रभो। एवं स्तुत्वा महादेवं वासुदेवः सहार्जुना प्रसादयामास भवं तदा ह्यस्त्रोपलब्धये। श्रीशाम्ब सदाशिवार्पणमस्तु। ॐ नमो भवाय सर्वाय रुद्राय वरदाय च पशूनां पतये नित्यम् उग्राय च कपर्दिने महादेवाय भीमाय त्र्यम्बकाय च शान्तये ईशानाय मखत्नाय नमोऽस्त्वन्धकघातिने कुमारगुरवे तुभ्यं नीलग्रीवाय वेधसे पिनाकिने हिवस्याय सत्याय विभवे सदा विलोहिताय धूम्राय व्याधायान पराजिते नित्यनीलिसखण्डाय शूलिने दिव्यचक्षुषे। हन्त्रे गोप्त्रे त्रिनेत्राय व्याधाय वसुरेतसे अचिन्त्यायाम्बिका भर्त्रे सर्वदेवस्तुताय च वृषध्वजाय मुण्डाय त्रिजटिने ब्रह्मचारिणे तप्यमानाय शिलले ब्रह्मण्यायाजिताय च विश्वात्मने विश्वसृजे विश्वमावृत्य तिष्ठते। नमो नमस्ते सेव्याय भूतानां प्रभवे सदा ब्रह्मवक्त्राय सर्वाय शङ्कराय शिवाय च। नमोऽस्तु वाचस्पतये प्रजानां पतये नमः। नमो विश्वस्य पतये महतां पतये नमः। नमः सहस्रीशरसे सहस्रभुजमृत्यवे सहस्रनेत्रपादाय नमो संख्येय कर्मणे। नमो हिरण्यवर्णाय हिरण्यकवचाय च भक्तानुकम्पिने नित्यं सिद्ध्यतां नो वरः प्रभो। एवं स्तुत्वा महादेवं वासुदेवः सहार्जुना प्रसादयामास भवं तदा ह्यस्त्रोपलब्धये। श्रीशाम्ब सदाशिवार्पणमस्तु। ॐ नमो भवाय सर्वाय रुद्राय वरदाय च पशूनां पतये नित्यं उग्राय च कपर्दिने महादेवाय भीमाय त्र्यम्बकाय च शान्तये ईशानाय मखत्नाय नमोऽस्त्वन्धकघातिने कुमारगुरवे तुभ्यं नीलग्रीवाय वेधसे पिनाकिने हिवस्याय सत्याय विभवे सदा विलोहिताय धूम्राय व्याधायान पराजिते नित्यनीलिसखण्डाय शूलिने दिव्यचक्षुषे हन्त्रे गोप्त्रे त्रिनेत्राय व्याधाय वसुरेतसे अचिन्त्यायाम्बिका भर्त्रे सर्वदेवस्तुताय च वृषध्वजाय मुण्डाय त्रिजटिने ब्रह्मचारिणे तप्यमानाय शिलले ब्रह्मण्यायाजिताय च विश्वात्मने विश्वसृजे विश्वमावृत्य तिष्ठते। नमो नमस्ते सेव्याय भूतानां प्रभवे सदा ब्रह्मवक्त्राय सर्वाय शङ्कराय शिवाय च। नमोऽस्तु वाचस्पतये प्रजानां पतये नमः। नमो विश्वस्य पतये महतां पतये नमः। नमः सहस्रीशरसे सहस्रभुजमृत्यवे सहस्रनेत्रपादाय नमो संख्येय कर्मणे। नमो हिरण्यवर्णाय हिरण्यकवचाय च भक्तानुकम्पिने नित्यं सिद्ध्यतां नो वरः प्रभो। एवं स्तुत्वा महादेवं वासुदेवः सहार्जुना प्रसादयामास भवं तदा ह्यस्त्रोपलब्धये। श्रीशाम्ब सदाशिवार्पणमस्तु। ॐ नमो भवाय सर्वाय रुद्राय वरदाय च पशूनां पतये नित्यं उग्राय च कपर्दिने महादेवाय भीमाय त्र्यम्बकाय च शान्तये ईशानाय मखत्नाय नमोऽस्त्वन्धकघातिने कुमारगुरवे तुभ्यं नीलग्रीवाय वेधसे पिनाकिने हिवस्याय सत्याय विभवे सदा विलोहिताय धूम्राय व्याधायान पराजिते नित्यनीलिसखण्डाय शूलिने दिव्यचक्षुषे। हन्त्रे गोप्त्रे त्रिनेत्राय व्याधाय वसुरेतसे अचिन्त्यायाम्बिकाभर्त्रे सर्वदेवस्तुताय च वृषध्वजाय मुण्डाय त्रिजटिने ब्रह्मचारिणे तप्यमानाय शिलले ब्रह्मण्यायाजिताय च विश्वात्मने विश्वसृजे विश्वमावृत्य तिष्ठते। नमो नमस्ते सेव्याय भूतानां प्रभवे सदा ब्रह्मवक्त्राय सर्वाय शङ्कराय शिवाय च। नमोऽस्तु वाचस्पतये प्रजानां पतये नमः। नमो विश्वस्य पतये महतां पतये नमः। नमः सहस्रीशरसे सहस्रभुजमृत्यवे सहस्रनेत्रपादाय नमो संख्येय कर्मणे। नमो हिरण्यवर्णाय हिरण्यकवचाय च भक्तानुकम्पिने नित्यं सिद्ध्यतां नो वरः प्रभो। एवं स्तुत्वा महादेवं वासुदेवः सहार्जुना प्रसादयामास भवं तदा ह्यस्त्रोपलब्धये। श्रीशाम्ब सदाशिवार्पणमस्तु। ॐ नमो भवाय सर्वाय रुद्राय वरदाय च पशूनां पतये नित्यं उग्राय च कपर्दिने महादेवाय भीमाय त्र्यम्बकाय च शान्तये ईशानाय मखत्नाय नमोऽस्त्वन्दकघातिने कुमारगुरवे तुभ्यं नीलग्रीवाय वेधसे पिनाकिने हिवस्याय सत्याय विभवे सदा विलोहिताय धूम्राय व्याधायान पराजिते नित्यनीलिसखण्डाय शूलिने दिव्यचक्षुषे हन्त्रे गोप्त्रे त्रिनेत्राय व्याधाय वसुरेतसे अचिन्त्यायाम्बिकाभर्त्रे सर्वदेवस्तुताय च वृषध्वजाय मुण्डाय त्रिजटिने ब्रह्मचारिणे तप्यमानाय शिलले ब्रह्मण्यायाजिताय च विश्वात्मने विश्वसृजे विश्वमावृत्य तिष्ठते। नमो नमस्ते सेव्याय भूतानां प्रभवे सदा ब्रह्मवक्त्राय सर्वाय शङ्कराय शिवाय च। नमोऽस्तु वाचस्पतये प्रजानां पतये नमः। नमो विश्वस्य पतये महतां पतये नमः। नमः सहस्रीशरसे सहस्रभुजमृत्यवे सहस्रनेत्रपादाय नमो संख्येय कर्मणे। नमो हिरण्यवर्णाय हिरण्यकवचाय च भक्तानुकम्पिने नित्यं सिद्ध्यतां नो वरः प्रभो। एवं स्तुत्वा महादेवं वासुदेवः सहार्जुना प्रसादयामास भवं तदा ह्यस्त्रोपलब्धये। श्रीशाम्ब सदाशिवार्पणमस्तु। ॐ नमो भवाय सर्वाय रुद्राय वरदाय च पशूनां पतये नित्यं उग्राय च कपर्दिने महादेवाय भीमाय त्र्यम्बकाय च शान्तये ईशानाय मखत्नाय नमोऽस्त्वन्दकघातिने कुमारगुरवे तुभ्यं नीलग्रीवाय वेधसे पिनाकिने हिवस्याय सत्याय विभवे सदा विलोहिताय धूम्राय व्याधायान पराजिते। नित्यनीलिसखण्डाय शूलिने दिव्यचक्षुषे हन्त्रे गोप्त्रे त्रिनेत्राय व्याधाय वसुरेतसे अचिन्त्यायाम्बिकाभर्त्रे सर्वदेवस्तुताय च वृषध्वजाय मुण्डाय त्रिजटिने ब्रह्मचारिणे तप्यमानाय शिलले ब्रह्मण्यायाजिताय च विश्वात्मने विश्वसृजे विश्वमावृत्य तिष्ठते। नमो नमस्ते सेव्याय भूतानां प्रभवे सदा ब्रह्मवक्त्राय सर्वाय शङ्कराय शिवाय च। नमोऽस्तु वाचस्पतये प्रजानां पतये नमः। नमो विश्वस्य पतये महतां पतये नमः। नमः सहस्रीशरसे सहस्रभुजमृत्यवे सहस्रनेत्रपादाय नमो सङ्ख्येय कर्मणे। नमो हिरण्यवर्णाय हिरण्यकवचाय च भक्तानुकम्पिने नित्यं सिद्ध्यतां नो वरः प्रभो। एवं स्तुत्वा महादेवं वासुदेवः सहार्जुना प्रसादयामास भवं तदा ह्यस्त्रोपलब्धये। श्रीशाम्ब सदाशिवार्पणमस्तु। ॐ नमो भवाय सर्वाय रुद्राय वरदाय च पशूनां पतये नित्यं उग्राय च कपर्दिने महादेवाय भीमाय त्र्यम्बकाय च शान्तये ईशानाय मखत्नाय नमोस्त्वन्दकघातिने कुमारगुरवे तुभ्यं नीलग्रीवाय वेधसे पिनाकिने हिवस्याय सत्याय विभवे सदा विलोहिताय धूम्राय व्याधायानपराजिते नित्यनीलिसखण्डाय शूलिने दिव्यचक्षुषे हन्त्रे गोप्त्रे त्रिनेत्राय व्याधाय वसुरेतसे अचिन्त्यायाम्बिकाभर्त्रे सर्वदेवस्तुताय च वृषध्वजाय मुण्डाय त्रिजटिने ब्रह्मचारिणे तप्यमानाय शिलले ब्रह्मण्यायाजिताय च विश्वात्मने विश्वसृजे विश्वमावृत्य तिष्ठते। नमो नमस्ते सेव्याय भूतानां प्रभवे सदा ब्रह्मवक्त्राय सर्वाय शङ्कराय शिवाय च। नमोऽस्तु वाचस्पतये प्रजानां पतये नमः। नमो विश्वस्य पतये महतां पतये नमः। नमः सहस्रीशरसे सहस्रभुजमृत्यवे सहस्रनेत्रपादाय नमो सङ्ख्येय कर्मणे। नमो हिरण्यवर्णाय हिरण्यकवचाय च भक्तानुकम्पिने नित्यं सिद्ध्यतां नो वरः प्रभो। एवं स्तुत्वा महादेवं वासुदेवः सहार्जुना प्रसादयामास भवं तदा ह्यस्त्रोपलब्धये। श्रीशाम्ब सदाशिवार्पणमस्तु। ॐ नमो भवाय सर्वाय रुद्राय वरदाय च पशूनां पतये नित्यं उग्राय च कपर्दिने महादेवाय भीमाय त्र्यम्बकाय च शान्तये ईशानाय मखत्नाय नमोस्त्वन्दकघातिने कुमारगुरवे तुभ्यं नीलग्रीवाय वेधसे पिनाकिने हिवस्याय सत्याय विभवे सदा विलोहिताय धूम्राय व्याधायानपराजिते। नित्यनीलिसखण्डाय शूलिने दिव्यचक्षुषे हन्त्रे गोप्त्रे त्रिनेत्राय व्याधाय वसुरेतसे अचिन्त्यायाम्बिकाभर्त्रे सर्वदेवस्तुताय च वृषध्वजाय मुण्डाय त्रिजटिने ब्रह्मचारिणे तप्यमानाय शिलले ब्रह्मण्यायाजिताय च विश्वात्मने विश्वसृजे विश्वमावृत्य तिष्ठते। नमो नमस्ते सेव्याय भूतानां प्रभवे सदा ब्रह्मवक्त्राय सर्वाय शङ्कराय शिवाय च। नमोऽस्तु वाचस्पतये प्रजानां पतये नमः। नमो विश्वस्य पतये महतां पतये नमः। नमः सहस्रीशरसे सहस्रभुजमृत्यवे सहस्रनेत्रपादाय नमो सङ्ख्येय कर्मणे। नमो हिरण्यवर्णाय हिरण्यकवचाय च भक्तानुकम्पिने नित्यं सिद्ध्यतां नो वरः प्रभो। एवं स्तुत्वा महादेवं वासुदेवः सहार्जुना प्रसादयामास भवं तदा ह्यस्त्रोपलब्धये। श्रीशाम्ब सदाशिवार्पणमस्तु। ॐ नमो भवाय सर्वाय रुद्राय वरदाय च पशूनां पतये नित्यं उग्राय च कपर्दिने महादेवाय भीमाय त्र्यम्बकाय च शान्तये ईशानाय मखत्नाय नमोस्त्वन्दकघातिने कुमारगुरवे तुभ्यं नीलग्रीवाय वेदसे पिनाकिने हिवस्याय सत्याय विभवे सदा विलोहिताय धूम्राय व्याधायानपराजिते नित्यनीलिसखण्डाय शूलिने दिव्यचक्षुषे हन्त्रे गोप्त्रे त्रिनेत्राय व्याधाय वसुरेतसे अचिन्त्यायाम्बिकाभर्त्रे सर्वदेवस्तुताय च वृषध्वजाय मुण्डाय त्रिजटिने ब्रह्मचारिणे तप्यमानाय शिलले ब्रह्मण्यायाजिताय च विश्वात्मने विश्वसृजे विश्वमावृत्य तिष्ठते। नमो नमस्ते सेव्याय भूतानां प्रभवे सदा ब्रह्मवक्त्राय सर्वाय शङ्कराय शिवाय च। नमोऽस्तु वाचस्पतये प्रजानां पतये नमः। नमो विश्वस्य पतये महतां पतये नमः। नमः सहस्रीशरसे सहस्रभुजमृत्यवे सहस्रनेत्रपादाय नमो सङ्ख्येय कर्मणे। नमो हिरण्यवर्णाय हिरण्यकवचाय च भक्तानुकम्पिने नित्यं सिद्ध्यतां नो वरः प्रभो। एवं स्तुत्वा महादेवं वासुदेवः सहार्जुना प्रसादयामास भवं तदा ह्यस्त्रोपलब्धये। श्रीशाम्ब सदाशिवार्पणमस्तु।